ಲಕ್ಷ್ಮೀ ಶ್ರೀ ಗುರುವೇ ನಮಃ. ಪೂಜೆ ಆರಂಭಕ್ಕೆ ಬರೋ ಸಂಕಲ್ಪ. ಅಚ್ಯುತಾಯ ನಮಃ, ಅನಂತಾಯ ನಮಃ, ಗೋವಿಂದಾಯ ನಮಃ, ಕೇಶವನಾಮ ನಮಃ, ಗೋವಿಂದ ವಿಷ್ಣು ಮಸನಾಥ್ ತ್ರಿವಿಕ್ರಮ ಅಮರ ಶ್ರೀ ಹರಿಶೇಷ ಪದ್ಮನಾಭ ಅಮರ ಶುಕ್ಲಾಂ ಪ್ರದರ್ಶನ ಸರ್ವೋಜ ಪ್ರಸನ್ನವದನ ಧ್ಯಾಯತೆ ಸರ್ವವಿಘ್ನೋಪಶಾಂತಿಯೇ. ಅಮ್ಮಮ್ಮ मम भक्त समस्त दुर्गक्षयद्वारा श्री परमेश्वर प्रीत्यर्थं शुभशवनमूर्त्याद्य ब्रह्मणि द्वितीय भरते श्वेतवराह कल्पे व्यवस्थमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमपदे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरु दक्षिणपदे शकाब्दे अस्मिन् वर्तमाने व्यावहारिकप्रभाते षष्ठी संवत्सराणां पराभवनाम संवत्सरे उत्तरायणे ग्रीष्मऋतौ मित्रमासे कृष्णपक्षे अष्टम्यां सुभद्रौ सौम्यवासरयुक्तायां रेवती नक्षत्रयुक्तायाम् अधिगण्डयोगयुक्तायां गोलगुणयुक्तायां गुप्तायां एवं गुणविशेषण विशिष्टयाम् अस्याम् अष्टम्यां शुभां पुण्यतिथौ कौण्डिन्यगोत्र भविष्यानुराध नक्षत्र वृश्चिकराशौ जातस्य चन्द्रसेन नामधेयस्य धर्मपत्नी समेतस्य धर्मेशस्य यजमानस्य शकुटुम्बक्षेमसर्य वीर्यविजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं समस्त मंगलावाप्त्यर्थं समस्त उद्योगपोषाद्यर्थं धर्मार्थ काम मोक्ष सद्विद्या फलपुरुषार्थ सिद्ध्यर्थं सिद्धित मनोरथ वाप्त्यर्थं श्री सत्यनारायण प्रीत्यर्थं सत्यनारायण प्रसादेन मनोदित सकलाभिष्टफल सिद्ध्यर्थं यथाशक्ति ध्यान आवाहन षोडशोपचारां पूजां करिष्ये। तदङ्गणपत्यादि मञ्जलो पूजाम् आदित्यादि नवग्रह पूजाम् इन्द्रष्ट दिग्बल पूजा तदङ्गणस पूजां करिष्ये। वनमालिकति शङ्गी चङ्गी चक्रे श्रीमन्नारायण विष्णु वासुदेव प्रेक्षितो गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। गणानाथ गणपतिं हवामहे कवि कवीना उवस्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानशृण्णो उदपिसीति सहस्रं श्री महागणपते नमः। ध्यायामि आवाहयामि महागणपते नमः। आसनं सर्पयामि महागणपते नमः। अर्घ्य सर्पयामि महागणपते नमः। आचमनीय सर्पयामि महागणपते नमः। मधुपर्कं सर्पयामि महागणपते नमः। स्नानं समर्पयामि महागणपते नमः। वस्त्रं समर्पयामि महागणपते यज्ञोपवीतं समर्पयामि महागणपते नमः। गन्धं समर्पयामि महागणपते नमः। अक्षतां समर्पयामि पुष्पाणि समर्पयामि धूपदीपं निवेदयामि सर्वोपचारपूजां समर्पयामि। अर्धे नवग्रह पूजा सूर्याय नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं पुष्पाणि समर्पयामि। चन्द्राय नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। अंगारकाय नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। बुधाय नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। बुधाय नमः। आसनं समर्पयामि बृहस्पतये नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। शुक्राय नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। शनैश्वराय नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। राघवे नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। केतवे नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। ब्रह्मणे नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। विष्णुवे नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। शिवाय नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। लक्ष्मीः नमः। आसनं समर्पयामि अर्घ्य समर्पयामि वस्त्रं वस्त्रं पुष्पाणि समर्पयामि। धूपदीपं निवेदयामि सर्वोपचारपूजां समर्पयामि। ஹரே கிருஷ்ண ஹரே கிருஷ்ண ஹரே கிருஷ்ண. அடுத்தது பிள்ளையாருக்கு ஒரு அருகம்புல்லால் ஒரு 10 அஷ்டத்தை சொல்லி பூஜை பண்ணிடலாம். அதுக்கப்புறம் அருகம் இது உதிரிப்புக்களால் பிள்ளையாருக்கு பூஜை ஒரு 10 வருஷம் அப்புறம். ஹரே கிருஷ்ண ஹரே கிருஷ்ண ஹரே கிருஷ்ண. ओम गणाधिपाय नमः। ध्रुवाय समर्पयामि। भासामुद्राय नमः। ध्रुवाय समर्पयामि। आहुवाय नमः। ध्रुवाय समर्पयामि। विनायकाय नमः। ध्रुवाय समर्पयामि। ईशापुत्राय नमः। ध्रुवाय समर्पयामि। सरस्वतप्रदाय नमः। ध्रुवाय समर्पयामि। एकदन्ताय नमः। ध्रुवाय समर्पयामि। उपवक्त्राय नमः। ध्रुवाय समर्पयामि। मूषकवनाय नमः। ध्रुवाय समर्पयामि। कुमारगुरुवे नमः। ध्रुवाय समर्पयामि। कपिलवन्नाय नमः। ध्रुवाय समर्पयामि। ब्रह्मचारिणे नमः। ध्रुवाय समर्पयामि। मोदकस्थाय नमः। ध्रुवाय समर्पयामि। सुरश्रेष्ठाय नमः। ध्रुवाय समर्पयामि। गजनासिकाय नमः। ध्रुवाय समर्पयामि। कविताफलप्रियाय नमः। ध्रुवाय समर्पयामि। कविताफलप्रियाय ध्रुवाय समर्पयामि। सुप्रसन्नाय नमः। ध्रुवाय समर्पयामि। सुरक्षिताय नमः। ध्रुवाय समर्पयामि। उमापुत्राय नमः दुर्वायुं समर्पयामि स्कन्दप्रियाय नमः दुर्वायुं समर्पयामि ओम नानाविधपरिमळपत्रपुष्पाणि समर्पयामि। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। नीलकण्ठाय सर्वेश्वराय सदाशिवाय श्रीमन् महादेव नमः। गुरु ब्रह्मा गुरु विष्णु गुरु देव महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। नीलकण्ठाय मृत्युंजय श्रीमन् महादेव नमः। ओम शिवकाय नमः। एकदन्ताय नमः कपिलाय नमः गजगन्नाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः धूमकेतवे नमः गणाध्यक्ष नमः बालचंद्राय नमः गजाननाय नमः वक्रतुण्डाय नमः शूर्पकर्णाय नमः हेरम्बाय नमः स्कन्दपुरुषाय नमः महागणपतये नमः नानाविधपरिमळपत्रपुष्पाणि समर्पयामि। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। नीलकण्ठाय मृत्युंजय सर्वेश्वराय सदाशिवाय श्री महादेवाय नमः। அடுத்தது சத்யநாராயண சாமிக்கு பூஜை பண்ண போகிறோம். So be with me. 108 அஷ்டோத்தரம், அதுக்கப்புறம் திரிசத நாமாவளி. சசங்க சக்கராத்தகிரி இடகுண்டலம் சபீத வஸ்திரம் சத்ரு யக்ஷணம் சார வக்ரசல சோபி வஸ்துவனமாமி விஷ்ணும் சரசாசரபுஜம் சாயயா பாரிஜாதிசை ஹேமி சிங்காசனோபரிகி ஆசிரமம் பூதசாம ஐ அக்ஷமணகிருதம். ஓம் ஸ்ரீம் ஹ்ரீம் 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 க்ளீம் நாராயண நம பாது பூஜாமி சேஷாயனே நம குந்தோ பூஜாமி कालस्वरूपिणे जग्गे पूजामि विश्वरूपाय नमः जाननाय पूजामि जगन्नाथाय नमः भूय पूजामि कमलनाभाय नमः नाभिं पूजामि जयकुशे नमः कुशं पूजामि लक्ष्मीविलासद्वक्षस्थलं वक्षस्थलं पूजामि सक्रादिगस्थान नमः स्थलं पूजामि चतुर्बाहवे नमः बाहुं पूजामि श्रीकण्ठाय नमः कण्ठं पूजामि चन्द्रमुखाय नमः मुखं पूजामि सत्त्वासने नमः पुत्रं पूजामि श्रीशाय नमः नासिकं पूजामि रवीन्द्रोचने नमः नेत्रे पूजामि दिव्यश्रोत्रे नमः श्रोत्रे पूजामि सर्वे आपिने नमः शब्दान्यानि पूजयामि। ओम श्रीं ह्रीं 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 सत्यदेवाय नमः पुरुषाय नमः नाथाय नमः साक्षिणे नमः स्वरूपाय नमः ज्ञानाय नमः ज्ञानप्रियाय नमः सत्यनिधयाय नमः सत्यसम्भाय नमः बोधाय नमः प्रभाय नमः सत्येश्वराय नमः सत्यक्रमिणे नमः विद्राय नमः मङ्गलाय नमः गर्भाय नमः सत्यसिद्धाय नमः वीताय नमः बोधाय नमः धर्माय नमः सत्यक्रजाय नमः सत्यसन्तुष्टाय नमः वाराय नमः पूर्णाय नमः औषधाय नमः सरस्वती नमः प्रवर्धनाय नमः विभ्ये नमः श्रेष्ठाय नमः ज्येष्ठाय नमः विक्रमाय नमः सत्यधर्मिणे नमः सत्यमेधाय नमः सत्यदीपाय नमः सत्यत्रुटाय नमः कालाय नमः वत्सलाय नमः वासवे नमः मेकाय नमः रुद्राय नमः ब्रह्मणे नमः अमृताय नमः वेदोक्ताय नमः सौत्रात्मने नमः भोक्ताय नमः सुशेत्राय नमः शङ्कराय नमः वैद्याय नमः भीष्माय नमः यमाय नमः मोहाय नमः सुनन्दाय नमः नारदाय नमः तपस्याय नमः सिंहाय नमः मृगाय नमः लोकपालकाय नमः सीताय नमः बोधाय नमः दिक्पालकाय नमः रुद्राय नमः भुजाय नमः गुरुवे नमः न्याये नमः साक्षिणे नमः सम्प्रदाय नमः वरण्वे नमः भावे नमः सत्याश्रिताय नमः श्रीपदाय नमः गुह्याय नमः नित्यानन्दाय नमः सदानन्दाय नमः नालाय नमः अस्त्राय नमः कालाय नमः बहाय नमः मुख्याय नमः जिह्वाय नमः दंशाय नमः नासिकाय नमः श्रोत्रे नमः चक्षुषे नमः शिरसे नमः आभरणाय नमः आयुधाय नमः श्रीदान में बोधाय में दिग्बाल बदलंद्र में गुरुवेन में न्याय में साक्षिणी में संप्रदाय में वरणवे में भावी में सत्याशिताय में श्रीपदाय में गुह्याय में नित्यानंदाय में सदानंदाय में नालाय में कालाय में बाहाय में मुख्याय में जिह्वाय में दंशाय में नासिकाय में श्रोत्रे में चक्षुषे नमः शिरसे नमः आभरणाय नमः आयुधाय नमः श्रीवल्लभाय नमः गुप्ताय नमः पुष्कराय नमः दुर्जाय नमः वामदाय नमः गुरुगुरुपिणे नमः प्राणाय नमः परमपुरुषाय नमः सत्यनारायणाष्टोत्तर सदारामावली संपूर्णम्। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। नीलकण्ठाय मृत्युंजय दुर्वेश्वराय सदाशिवाय श्रीमन्महादेव नमः। वनमालिक दिशांकी शंकी चक्रेशानंदगे श्रीमन्नारायण विष्णु वासुदेव रक्षतु। அடுத்தது திரிசத நாமாவளி 300 சொச்சம் படிக்க போகிறோம் மகாவிஷ்ணுக்கு. ओम श्रीं ह्रीं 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 क्लीं महाविष्णुवे नमः पद्मनाभाय नमः वैकुण्ठाय नमः गरुडध्वजाय नमः जितेन्द्रियाय नमः जितोत्पोताय नमः निर्मलाय नमः निर्मपल्लवाय नमः नारायण नमः विश्वरूपाय नमः ऋषिकेशाय नमः सनातनाय नमः निष्कलङ्काय नमः निर्द्राय नमः निर्ममाय नमः निर्द्राय नमः निर्मलाय नमः निर्ममाय नमः निर्मलसाय नमः लक्ष्मीपते नमः भूमिपते नमः त्रिविक्रमाय नमः चारुरूपाय नमः चारुहासाय नमः चारुभुजाय नमः चारुभूषणाय नमः दामोदराय नमः जगन्नाथाय नमः गोलभाराय नमः मुरत्तकाय नमः वेदवेद्याय नमः वेदरूपाय नमः वेदाङ्गाय नमः वेदप्रियाय नमः वेदप्रेम विश्वम्बराय नमः विरूपाय नमः तत्त्वज्ञाय नमः पुरुषोत्तमाय नमः शेषशायिने नमः महाभोगिने नमः मध्यस्वरूपाय नमः जनार्दनाय नमः निर्विक्राय नमः नित्यज्ञाय नमः नित्यतृप्ताय नमः निरङ्कुशाय नमः जिष्णवे नमः मुकुन्दाय नमः गोविन्दाय नमः उपेन्द्राय नमः वामनाय नमः अच्युताय नमः संसारवैरिणे नमः कंसाय नमः वरदाय नमः निरङ्कन्तकाय नमः नरकान्तकाय नमः श्रीरामचन्द्राय नमः श्रीरामचन्द्राय नमः सीताय नमः श्रीकराय नमः प्रभुवे नमः नरसिंहाय नमः श्रीनिवासाय नमः गुरुगुरुमाय नमः शङ्कराय नमः परात्पराय नमः परब्रह्मणे नमः परं ज्योतिषाय नमः परन्तपाय नमः नीलकण्ठाय नमः। वासुदेवाय नमः मधुरभुवे नमः हयग्रीवाय नमः शत्रुभुगे नमः सर्वज्ञाय नमः सर्वकाय नमः शादेवाय नमः सत्यधर्मपालाय नमः शङ्करबाणाय नमः शङ्करबाणाय शङ्करबाणाय नमः क्रोडोर्भय नमः गोतोत्राय नमः सत्वाचिन्म सत्यसङ्कल्पाय नमः सुरुचुन्द्र विलोचनाय नमः महामाय नमः महाभोगिने नमः मोहिनी रूपधारकाय नमः माधवाय नमः पुण्डरीकाक्षाय नमः दैत्याय नमः दैत्याय नमः दास्यवासाय नमः ब्रह्मण्ये नमः ब्रह्मजनकाय नमः बलभद्राय नमः भगवन्तकाय नमः अनन्ताय नमः कामजनकाय नमः केशवाय नमः सूत्ररूपतृप्ताय नमः संकर्षणाय नमः सर्वसाक्षिणे नमः सत्यज्ञाय नमः सर्वतोमुखाय नमः हिरण्यगर्भाय नमः भूगर्भाय नमः सुरण्डुवे नमः भूतभवनाय नमः दशरूपधाराय नमः सौराय नमः दासरेहाय नमः धनवन्ताय नमः यज्ञरूपाय नमः यज्ञभक्त्राय नमः यमलार्जुनपञ्चनाय नमः सेतुभद्राय नमः सेव्याय नमः षष्ट्यानन्द विग्रहाय नमः सहस्रशीर्षाय नमः सर्वात्मनाय सुराक्षसाय नमः सुधदासरे नमः सुग्रीवपर्यभक्तवाय नमः गोपालबालसुप्रीताय नमः गोरक्षणदुरत्राय नमः गोवर्धनस्थलदेवताय नमः गोपीजमनप्रियाय नमः सुरकम विभे नमः सन्तुबृन्दावन सख्यते नमः सप्तवरुभिदेक नमः सीतापते नमः शोभप्राचीन नमः सृष्टिस्थित्यर्थकारकाय नमः विश्वक्षणाय नमः विरदज्ञाय नमः विश्वरूपदर्शकाय नमः अज्ञाननमिराजनम विज्ञानपति चंद्रमितेन भानुस्वरूपति जेत्रेण बालेन्द्र द्वारा बालकाय नमः कम्बुग्रीवाय नमः कामरूपिणे कोशिके कृतराष्ट्राय नमः कोटिगन्धर्व लावण्याय नमः कोटीसूर्य समप्रभाय नमः कलानेमि प्रणयहाराय नमः केशिदेशने नमः कलात्मने कविदुर्जने नमः वैकुण्ठेशाय नमः सुमसमाराय नमः सतिगतये नमः दयानिधये नमः वनमालिने नमः हंसरूपाय नमः बालधार्याय नमः अव्याय नमः पाञ्जनाय नमः श्रीमते नमः सहस्राक्षि नमः सहस्रपते नमः सनकादि मुनिस्तर नमः सर्वलोके हितेराय नमः सुराक्षस नमः सुधात्रे नमः सुग्रीवपर्यपन्तवाय नमः गोपालबालसुप्रीताय नमः गोरक्षणदुरन्तराय नमः गोवर्धन सलदैत्रे गोपीजमनप्रियाय नमः बाह्यदाय नमः भवनाहमीय नमः भयाकृते नमः भयानाथ मन बाह्यदाय भवनाहमीय भयाकृते नमः भयनाचनाय नमः भरद्वाजकृजाते भूत भव्यभास्कर क्षीराब्धि सायिने नमः क्षीराब्धि सायिने नमः कपिले नमः भगवते नमः भक्तवत्सलाय नमः गजेन्द्र वर्ताय नमः शान्ताय नमः मुसुकुन्दवरप्रदाय नमः परमात्मने नमः भूतनारायण नमः पुण्यक्षेत्रकेतनाय नमः वज्राद्रात्मश्रेष्ठ प्रणव पुरुषोत्तम योगी पद्मनलय नमः यशोधनन्दनाय नमः निगमार्थ संवेद्य नमः नागमन्द कलात्मक हिरण्यकक्षु हिरण्यक्ष निशुद्राय नमः शिशुबालासरे क्षेत्रे नमः सकलाधर्माञ्जनाय नमः वीतरकमय विश्वरात्मने भीष्मपति प्रदायकाय नमः अनाथनित्राय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः काव्यमन्त्राय नमः धन्वन्तराय नमः देवनकाराय नमः दात्राष्टकुलन्तकाय नमः ओंकार रूपाय नमः पट्य नमः हनुम परिषगते नमः नारायण नमः नारद समस्त नमः प्रतिमा भीम पराक्रम रुक्षभाय गोसुपदाराय नमः भातुभक्तदेशकाय नमः अधोक्षाय धीरमध्यमे नमः वनमालिने नमः अंशरूपाय नमः पार्थसारथ्य अव्यय नमः पाञ्चजन्य श्रीमते नमः सहस्राक्ष नमः सहस्रपते नमः सनकादि मुनिस्तर नमः सर्वलोके हितेराय नमः सुरक्षित नमः सुधात्रे सुग्रीवपर्यपन्तवाय नमः गोपालबालसुप्रीताय नमः वृक्षभाय गोसुपदाय नमः पार्थमुकुटप्रदेशकाय नमः अधोक्षभाय दीनमध्यमे नमः वनमालिने नमः हंसरूपाय नमः पार्थसारथ्याय नमः अव्यय नमः पाञ्चजन्य ताराय नमः श्रीमते नमः सहस्राक्ष नमः सहस्रपति मन सुलाय नमः क्षेत्र क्षेत्र बलाराधाय नमः रुक्मिणीसाय नमः रावणाय नमः वरन्तकाय नमः पीताम्बराय नमः देवाय नमः श्रीवत्संगाय नमः ध्रुवाय नमः हराय नमः अप्रमेयाय नमः सदानन्दाय नमः प्रद्युम्नाय नमः सकलप्रियाय मानसमदनाय नमः मानसमदनाय नमः नेत्राय नमः दालकप्रणकारकाय नमः दिव्यचन्द्रलिप्ताय नमः कस्तूरितिलकज्वलाय नमः अविद्यानाशकाय नमः धात्रे नमः दापद्राय नमः वैरकाय नमः नीलवर्णाय नमः शुक्रवाय नमः शुक्रवाय नमः दिव्यप्रणभूषणाय नमः नरेन्द्राय नमः प्रशात्मनाय नमः त्रिधाम्नाय नमः द्वारकपतये नमः आधिपत्य रहिताय नमः शाश्वताय नमः श्रेष्ठपोषकाय नमः अपद्बन्धुवे नमः विदंसिने नमः भुक्तिमुक्तिफलप्रदाय नमः शेषाद्रिकलिदेवासाय नमः प्रहलाद परिपालकाय नमः श्रीविकृतवासिने योगिद्याय नमः शामकाय नमः देवकीनन्दनाय नमः कलनीय नमः नन्दगिरिय नमः पादराय नमः दत्तात्रेयाय नमः महातेजसे नमः अन्न जन्ममृत्यु जराभाराय नमः अनुयुताय नमः वालयन्त्राय नमः विभीषण वरप्रदाय नमः सबरीता बलविजयाय नमः यमुनाकृतलोलपाय नमः काकासुरमदभक्तिं गङ्गानगपदब्जाय नमः निश्चयम्यापतिकं नमः प्रलयादि सम्पदाय नमः वडभद्रमासाय नमः मार्कण्डेय मुनिस्तर नमः सर्वलोके हितेराय नमः सुरक्षित नमः सुन्दरात्रे सुग्रीवपर्यपत्यवाय नमः गोपालबालसुप्रीताय नमः गोरक्षणदुरन्तराय नमः गोवर्धनसलदेत्रे गोपीजमनप्रियाय नमः बाह्यदाय नमः भवनाहम्ये भयकृते नमः भयनाचनाय नमः अक्षोभ्य अर्थज्ञानपतिमय शिवलिङ्गप्रतिष्ठिमय मधुरवासलोडोपविन्दनिकृततृणवतीमय मनोहसमवसरम गुहमित्रं दममन्त्रेण कण्टकनवरप्रति सबरीतबलभुजेन यमुनाकुञ्ज लोलुभयमय तृणीकृततृणवते नमः। अलयसमय द्रौपदीमाण रक्षमाणतमय जामज्ञाम शाणदातिनिषन्म सूत्रभयमय राजेन्द्राय नित्यानन्दाय नमः शाखाय नमः। राजेन्द्र वर्ताय नमः सर्वमङ्गलदायकाय नमः श्री शत्रुनाथ स्वामिने नमः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। அடுத்தது நம்ம மகாலட்சுமி பூஜை பண்ண போகிறோம். 108 அஷ்டத்தை சொல்லி துளசி அல்ல, துளசி எல்லாம் இல்லை தலையா இல்லை தலை. ஓம் ஸ்ரீம் ஹ்ரீம் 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 க்ளீம் ஸ்ரீம் ஹ்ரீம் ஹ்ரீம் க்ளீம் பிரகிருதே நம உச்சதே நம வித்யே நம சுரபதகிருதப்பிரதாய நம சித்தியே நம புத்தியே நம சுரபியே நம பரமாத்மிகே நம வாசே நம பத்மேலே நம பத்மாய நம சுஷே நம சுகாய நம சுதாய நம தன்யே நம ஹிரண்மயே நம லக்ஷ்மி நம நித்யபிஷ்டாய நம விபார நம ஆதித்ய நம தித்தாய நம திப்தாய நம உஸ்தாய நம உஸ்தாய நம கமலாய நம காந்தாய நம காமாட்சி நம க்ஷோத்ர நம மனுகிரப்பிரதாய நம புத்தியே நம அனகாய நம ஹரிவல்லபாய நம அசோகாய நம அமிர்தாய நம திப்தாய நம லோகசோக விநாசினி நம தர்மலயாய நம கருணாய நம லோகமாத்ரே நம பத்மபிரியாய நம பத்மஹஸ்தாட்சாய பத்மநாபபிரியாய நம பத்மலாதராய நம தேவி நம புண்ணியவந்த நம சுப்ரசன்ன நம பிரசாத முக்கிய நம பிரபாய நம சந்திரவதன நம சந்திர சதுர்புஜாய நம இந்திரியாய நம இந்திரசீர நம ஆலஜனி நம புஷ்டியாய நம சிவாய நம சிவகரி நம விசர்ஜன நம பிரீத்தி புஷ்கன்ய நம. சுப்ரசன்ன पद्म कैम पद्मा प्रिय पद्मलधरमय देवी मे पुण्यधर्म सुप्रसन्नाय मा प्रसाद मुख्य मा प्रभाय मा चंद्रवदनाय मा चंद्र सदुर्भय मा चंद्र सदुर्भय मा चतुर्भुजाय मा चंद्ररूपाय मा इंद्रियाय मा इंद्रिशीर मा आलजनेन पुष्ट्याय मा शिवाय मा शिवहरि मा विसर्जनेन मा प्रीति पुष्करण्य मा शांत्याय मा शुक्लांबल्यामर्य मा श्रिये मा भास्करे मा बिल्बलियाय मा वररोगाय मा यशस्वी मा उत्तरांगण्य मा हरिणी मा खेम मलय दंडान्य मा सिद्धि मा शरणसौम्य मा सुप्रदाय मा निर्विवेश लक्ष्मण मा विश्वजन में प्रीति पुष्कर में शांत्याय में शुक्ला मलयामर्य में श्रीये में भास्कर में बिलबिलिय में वररोगाय में सुषमा में उत्तरांगण्य में हरिणी में के में मालिनी में दंडानिगर में सिद्धि में शरण सौम्य में सैन्य सौम्य सुप्रदाय में निर्विवेश लक्ष्मण वसुप्रदाय में हिरण्य प्रक्रम में संप्रदाय में जय में मंगलदेवी विष्णु वर्चस्व में विष्णुभद्राय में प्रसन्नाक्ष में नारायण समस्थित में दारिद्र्यदर्शन सुरभद्र वारिणी में महादुर्गा में महाकाली में ब्रह्मा विष्णु शिवात्मिका में त्रिकालिंग संपन्न भुवनेश्वरी नानाविध परिमल भद्र पुष्पाणि समर्पयामि। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। नीलकंठाय मृत्युंजय सदाशिवाय श्रीमन्महादेवाय நமः। அடுத்து திரிசதநாமாவளி சொல்லி மகாலட்சுமிக்கு கண்டினியூ பண்ணுறோம். 300 சொச்சம் அஷ்டோத்திரம் சொல்லி ஓம் ஸ்ரீம் ஹ்ரீம் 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 அஜாய நமः அஜராய நமः அமலாய நமः அனந்தாய நமः அனிமத்யாய சித்தே நமः सिद्धि नमः असिद्धि शक्ति नमः अनकाय नमः अतुल्याय नमः अतुल्याय नमः सिद्धि नमः अमृतप्रदाय नमः अनकाय नमः अच्युतराय नमः परिसिन्ह नमः नदे विष्णुदोहिन नमः अभिमात्म महिमा हिताय नमः अभिमात्म महिमाय नमः अनुसुखप्रदाय नमः आद्य नमः आदिलक्ष्मी आदर्शलक्ष्मी अडलक्ष्मी आरोग्यदाय नमः अमरनाथ विनाशम इंद्रियाय नमः इंद्रियाय नमः इंद्रमुख्याय नमः इच्छाय नमः इनकोटिप्रपति नमः ईलाय नमः इंद्रब्रह्ममध्यस्थ नमः इष्टबलप्रदाय इंद्राभिष्क्राय नमः इंद्रादिसुरे इंद्रादिसुरवंद्य ईश्वरी में उद्योग इंग्रसेन देवता में उत्कृष्ट शक्ति में उत्कृष्ट में उद्राय में उत्साह में उद्रसागर में दसरा में उत्पत्ति करण उत्साह स्वरूपेण ऊडायन में ऊर्नि स्वर में ऊर्मिकाय में ऋग् सम संवेद्य मनोनाद्रण गणेश रुजु रुजु रुजुमार्ग वृक्षम एक में एकांत संवेद्य में उडने कुडरिक में एला प्रश्न स्वरूपे में एनंग मधु स्वर में जुद्ध बल पर्यंक में ऐश्वर्य बलदाय में ओंकार रूपिण में ओदनदाय में ओदेश में ओंकार रूपिणी में ओदनदाय में ओजस्वी में ओष्ट उद्रुवाय में औदर्याग्न गंभीर में औनजगड़ समस्त में अंबुजाक्ष अंशमति में अंबुजाक्ष अंशमति में अंगीकृत जगद्रेव अद्भुत ब्रह्म अभिहरण में अव्यय में अच्युताय में कमलाय में करुणाभाग्य में कमलोद्भवनि में कल्याण कारण में कांताय में कणबद्ध विधिन में कंबुग्रीवाय में कंबुरजाय में कर्णय विष्णु में कामिन्य में कामजनय में कलकुंद रूपराय में कलकुंद रूपराय में कला संग्रासक साय में करुण लोचन में करुण कुंडल समृद्ध करुणानंद में करुण समृद्ध कमलाय में कामधोबिन में कामरूपाय में कमलिन में कनकाप्रदान में करुणावतंस में कस्तूरी चरण में कलध्वज स्वर्ण कमलाय में कलबाक्ष में कलकंठय में कल्पिष्ण काश्मीर से लेवने में कलबोधि संपूजा में कणांग में बीडिगाय में कमड़ा कल शरण में गरिकुब पवित्र कठिन में सेवन में ख्याति प्रदाय में खंडित शौच प्रभुने में से सगधिपति वाहन में कलपति भृष्म में देही में धीरे धीरे श्रेय में नारायण में कांता में नारदादि समस्त में बुद्धि में भीम पराक्रम रुक्षभय में पोस्तु पदार में बौद्ध बुद्ध देश में अध्यक्ष में भगवती चारण में गंभीर में कमला में कदु सुंदर कामिन्य गुणातिरण्य में गुणातिरण्य में गुरुपद प्रवर्तन में गजंडा गुरु सुना कलसामृत शेषन में कुलभविन गुणवतीन गोदाम जीवन में गति प्रदाय में गुणमयी में गोत्तरीय गोरदाय में कर्महंतर में गणांत में कलिदाक्ष मंगलाय में गणपति परमरक में श्री सच्चिम चंद्रिका चंद्रगोड़ी समप्रमे संपेष्ण सम्मे चिन्मय में चित्रूरूपिण में चांद्रिका विदेश में शार्वंगे में सारे कामिन में सत्य वेद बोधन सम्मे में सरहर में श्री में सतरा जिन्म जीव जगत में जगत कति में जगन्मोहन रूपिणी में जगदात्री में जगतभद्रे में जगदानंद कारिण्य जगत जननी जगत विद्यन जगत वीत्सनागरी में जगत योनि में जेवा जीवन में जगत मात्रे में जैवा पुत्र में जगत विशेष सामर्थ्य में दर्शागर में देवी देव प्रिय में देवी में दिने दिने विनाश में दात्रो अंतर्दवर दिव्य वर्ण भूषण में निरंजनाय नमः। जितज्ञान विग्रह में जल जल मंदिर में जज्जामृत श्रीरमण डोल दिशेष भूरमण डोल दक्षिण निर्णय में दक्कावधि में तेज में तपसाराय नमः। तरति पानी पाने में त्रिलोक सुंदरी में दुष्टि में तुष्टि में तृप्तिरूपिणी में दावत्रय संघाते में संगत में दर्शाकरण में देवी देव प्रिय में देवी में दीने दिने विनाश में दात्रियो दमहंदर में दिव्य विष्णु में देव मात्र में दुर्भाय में दिग्बल विष्णु में दयावद्य में दक्ष में दिव्य कदि प्रदेश में दुर्दक में दुर्व्याय में दिव्य में दानजरा प्रिय में दासी निकुतिका में दारिद्र्य कोक संधि में धर्मदाय में धनदान में द्रव्य में दिरे में दर्दे को संग में धर्मदाय में धर्मसराय में धनदान्य प्रदय में देवी में दिरे में धर्मप्लय में धर्म कामाक्ष मुक्तान में दान कम्य में धर्मशिलय में धान्य में दात्री से सेवते हैं त्यात्र पक्ष में देहि में धीरे जनश में नारायण में कांता में नारद संस्कृत में पृथ्वी में नित्यायमान आश्रम बधोद्विधनैव पद्माय पद्मजल सन्धिपय पद्मालय पराशक्ते पद्माक्षय पद्ममालिन्यम परमानंद निश्याब्दन्म प्रणंद वासिन्म पद्मनाभ भागस्तर पद्मस्वरूपिन्म बाललोचन समस्తం బుల్లబురు లోచన బాలగాస్तर బాలజన్మ బుల్లబ జగన్మ భోగిజన్మ బ్రహ్మవజన్మ బ్రహ్మజన్మ బ్రహ్మవిష్ణమ బ్రహ్మవాదిన్మ భార్గవ్య భారతేన భద్రాయన్మ భద్ర धर्म भद्रभूषण में उक्ति मुक्ति प्रदान भगीनीय भजनीय पदा पूजन भक्त भक्तधर्म पूजन भाग्यवश कोशय माने मायेन्म मनोज्ञराधान मंजुलाधर वल्लभाय महाविद्यन्मः महामायन्म महामेधायन्म महाविद्यन्मः महवरण संपूर्ण महभाग जनश्रेयम नारायण कांतम नारदास समस्तन्मय निरवध्यन्म निरंजनायम निर्मल गानजनम निरिहायम निशेषात्मिकाम नित्यायम निर्मलाय महा नित्यायम नानस्य महा महा बधुधरेव पद्मायन बंधुजिल संदीपायन पद्मालय पराशक्ति पद्मोरणि प्रणंद वासिन्य परमानंद निषेध प्रणंद वासिन्य पद्मनाभ वागस्थान परमस्वरूपिण्य बाललोचन समस्त बुल्लंबरुगु लोचनम बालहस्तान बालजलसेन बुल्लमंग ब्रह्मविद्यन ब्रह्मजन्म ब्रह्मविष्टायम ब्रह्मवादिन्य भार्गव्य भारतीन भद्रायम भद्रभूषण भारदेव भद्रायम भद्रभूषण भक्तमुक्ति प्रदायम भगीनी भजनीय पदाम्बुजे देवी भाग्यवश कोसराय माये मनोज्ञराधान्य मधुलद्र बल्लभे महाविद्यन महामयम महामेधन महाविद्यन महमद्दीन महागुरुणी संपूर्ण महाभाग्य जनश्रेयम नारायण मन कांतम नारदास समस्त भीम महाप्रभयन महद्दिन महालक्ष्मी महदय यमदक्षिण समिति में योग प्रदाय में यज्ञेश में यज्ञ प्रदाय में यज्ञेश परिवेश में यशस्वी में योगे में योग्य में अवतार में महाप्रभयन महद्दिन महालक्ष्मी महदय में यमदक्षिण समिति में योग प्रदाय में यज्ञेश में यज्ञ प्रदाय में यज्ञेश परिवेश में यशस्वी में योगे में योग्य में अवतार में सेवित में यशस्कर में यशोय में इंद्रदश देव Mama. रत्न कपड़ा में रामायण रसंग शोभिनी में राजेंद्र जो कोटि रत्नगर्भमे रमयम रसंगे रूपल अवनिषेदिम रम्य करम रमणीय गुणरूपेम रत्नोत्करद्भवाय रमायम रसंगे रूपणीय नमः। राजाधिराज्य कोटिराशि लोकद्रेहितेम लक्ष्मी ललायम लक्ष्मीतेम लोकबन्धेम लोकवन्देम लोकद्रगुणातेम लीलवतेम लावण्यमृतवर्षिण्य वायुस्नवरहैम वर्धायम मिजुवासकुशलम वसुधायम विष्णु श्री महालक्ष्मी அடுத்தது ஐயோ इंदुवारे वर्षस्यो रामलिंग प्रत्याज वज्राधरिकृतं दडगति सन्तानं एकविदुषुवार्पणं आयतनं शिवपूजनां कृतनाम सहस्रणे एकविदुषुवार्पणं उभयासरच नन्दि वानमेज भस्मलिपि सुरङ्गम् एकविदुषुवार्पणं सलकमेषु प्राणं दलकां दशगोपयो यज्ञकोटि सहस्रं च एकविदुषुवार्पणं तन्दिकोटि सहस्रं कोटिकन्यां खातानं एकविदुषुवार्पणं बिल्वणादर्शनं मणिशपतनं पापनाचनं मुखोरपापशमम् एकविदुषुवार्पणं सहस्रवेदबलक्षिब्रह्मसार्पणं पुच्छते अनिवृतकोटीनाम् एकविदुषुवार्पणम् अन्नादान सहस्रजु सहस्रबोलेन द्वदानिकजन्म पापानि एकविदुषुवार्पणं बिल्वस्तोत्रमतपुण्ये एकपटे सुसन्नितः शिवलोकम् अवाप्नोति एकविदुषुवार्पणं दर्शनाभिरुच्यस वचना भावनाचनम् अघोरपापसंहारम् एकविदुषुवार्पणम् एकं च बिल्वत्र च कोटि यज्ञमलनोति महादेवी पूजार्थम् एकविदुषुवार्पणम् ஓகே சொல்லியாச்சா. அடுத்தது பஞ்சாயத்து சோஸ்திரம். நாராயண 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 கல்யாண ரூபாய கலோச்சனானாம் கல்யாணதாத்ரே கருணா சுதாத்ரே अंबाजी दिव्यायुध चतुर्थराय वादालयाधि। नमो नमस्ते नारायण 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 नारायणात्यादिजापत्पिरिचैमत्तै सदा पूर्ण महालयाय सुदीतकाङ्गोपम वारिमग्न निवर्तिताताशेषुरुजे नमस्ते नारायण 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 नारायण। ब्रह्ममुहूर्ते परितः स्वभक्तैः सन्तुष्ट सर्वोत्तम विश्वरूपः स्वतैव संसेवकरूपं सृष्टे बाधालयाधीश नमो नमस्ते नारायण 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 नारायण। बालार्जुकिया दवसन्निधाने दिव्यान्नदाना परिपालयति सदा भक्ति च पुराणरत्नं संसेविदायास्तु नमो हरे ते नारायण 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 नारायण। नित्यं दुषिते निजपूजिताय मात्रा च पित्रा च तदोदवेन सम्पूजितायास्तु नमो नमस्ते नारायण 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 नारायण। नारायण नारायण। अम्मा अनन्तरमय्यमयि प्रणीतं स्वल्पं पडति नरस्त्रिकालं वादालये यश्वकृपाबलेन लभेत सर्वाणि च मङ्गलानि। नारायण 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 नारायण। हरे कृष्ण। गुरुवादपुरी सर्वं सुतिरत्नं प्रतां सुमङ्गलं स्यात् कृतिसाभिषेक हरिस्वयं दूरदिनादुल्यदेहकान्ति। नारायण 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 नारायण। नारायण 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 नारायण। हरे कृष्ण हरे कृष्ण हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। नीलकंठं जय सर्वेश सदाशिव शिव महोदय नमः। नमस्ते श्री महामाये शिबिडे सुरभुजिते शङ्खचक्र गदाहस्ते महालक्ष्मी नमस्ते। नमस्ते गरुडारूढे बलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमस्ते। सर्वज्ञे सर्ववते सर्वदोषभयङ्करी सर्वदुःखहरे देवी महालक्ष्मी नमस्ते। Mama. सिद्धि बुद्धि प्रदादेवी भुक्ति मुक्ति प्रदायिनी मंत्रमूर्ति सदा देवी महालक्ष्मी नमस्ते। आद्यंत्र देवी आदिशक्ति नमस्ते। योग योग संपूजे महालक्ष्मी नमस्ते। आद्यंतरिक देवी आदिशक्ति नमस्ते। योग योग संपूजे महालक्ष्मी नमस्ते। सूक्ष्म महारत्न महाशक्ति नमस्ते। महापापहरे देवी महालक्ष्मी नमस्ते। महापद्मासन देवी परब्रह्मस्वरूपिणी परमेश्वरी माता महालक्ष्मी नमस्ते। श्वेतांबरधर देवी नालंकारभूषिते जगस्ते जगन्माता महालक्ष्मी नमस्ते। महालक्ष्मी अष्टभ्रमनरगा सरस्वती मवाप्नोति राज्यं प्राप्नोति सर्वतः। ये काले पठि नित्यं महापापविनाशनं त्रिकालं ये पठि नित्यं धर्म अन्य त्रिकालं ये पठि नित्यं महाचतुर्विनाशनं महालक्ष्मी प्रसन्ना भर्ता शुभः। हरे कृष्ण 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 हरे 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 राम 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 हरे नीलकंठं जय सुवीर सदा शिवाय। श्रीमन् महादेव गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरा गुरु साक्षात् परब्रह्म तस्मै गुरुवे नमः। आंजनेय पादराणं कान्यति कमली विग्रहं पादे दुपरमलव संभायामि वामनन्तरं यत्र यत्र नातिकेत्रं सर्वत्र पापपारि परिपूर्णवचनं मार्गमराक्षं मनोदुर्लभमार्गविवेकं जिनेन्द्रियं जितिमरामृतमदात्मकमणमिक्यं श्रीरामदूतां प्रशान्तमामि नीलकण्ठां मृत्युञ्जय दुर्वेदाय सदा शिवाय शिव महादेव नमः। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै गुरुवे नमः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे नीलकण्ठां मृत्युञ्जय दुर्वेदाय सदा शिव श्रीमन् महादेव नमः। श्रीराम राम रामेति रमे रमे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वर्णने। श्रीराम राम रामेति रमे रमे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वर्णने। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै गुरुवे नमः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। श्रीराम राम रामेति रमे रमे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वर्णने। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वरः सुब्रह्मण्यम सुब्रह्मण्यम षण्मुखनाथ सुब्रह्मण्यम गुरुचरणभव सुब्रह्मण्यम शिवचरणभव सुब्रह्मण्यम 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 षण्मुखनाथ सुब्रह्मण्यम हर हर शिव शिव सुब्रह्मण्यम शिव शिव हर हर सुब्रह्मण्यम शिव सुब्रह्मण्यम सुब्रह्मण्यम। பிள்ளைவாத்ராஜ் சத்யநாராயண சுவாமி பூஜை இன்னையோட இதோட முடியறது. ஓகே, ஸோ நிவேத்தியம் பண்ணிட்டு சுவாமியை க்ளோஸ் பண்ணல. சுவாமி வந்து நீ பூஜை முடியாது. ஓகே, वाताचम महालक्ष्मी तांबूल समर्पयामि तांबूलम अर्पय समर्पयामि वासपिल्लरे कोल्लपिल्लरे कोल्लूर मूलांबिके सत्यनारायण स्वामी गुरुवायूरप्पा स्वामिनाथ स्वामी महालक्ष्मी आंजनेय गुरुवायूरप्पा मधुरकाली अम्मा सवेर माரியம்மா கொல்லூர் மூலாம்பிகை காமாட்சி மீனாட்சி கரிவாளே ஆஞ்சநேயா நீங்கள் தான் காப்பாற்றணும் சுவாமிநாத சாமி. ஹரே கிருஷ்ண ஹரே கிருஷ்ண ஹரே கிருஷ்ண ஹரே கிருஷ்ண. அடுத்தது மந்திர புஷ்பம் சொல்லிட்டு யோவா புஷ்பம் வேதா புஷ்பான் பிரஜாவான் புஷ்பான் பவதி சந்திரமாவா அவான் புஷ்பம் புஷ்பான் பிரஜாவான் புஷ்பான் பவதி ஏவம் வேதா யோபோமாயத்தனம் வேதா ஆயத்தனவான் பவதி ராஜாதிராஜாய பிரசங்க சாயினே நமோ வயம் வைஷ்ணுனாய குர்மகே சமேகா மாங்கா மகாமாய மக்யம் कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। कर्पूरैनाञ्जनं समर्पयामि। ஸோ என்னோட பூஜை முடிஞ்சது. And I will be very thankful to all who join with me. And so பூஜை பொருட்கள்லாம் பேக் பண்ணி வச்சுட்டு நாளைக்கு ரைட்டா சுவாமி இன்னைக்கு அலங்காரம் பண்ணது முடிஞ்ச மட்டும் பண்ணி வச்சுருக்கேன். Okay, and thanks everyone for joining me. And இந்த சுவாமி வந்து ரொம்ப வருஷமாக நான் பூஜை பண்ணிகிட்ருக்கேன். அது 7, 8 மணி 9 மணிக்கு பண்ணியிருந்தேன். இப்போ வந்து லைவ் ஆரம்பிச்சதுக்கப்புறம் 6 மணி 6 to 6:30 ஆரம்பிச்சு நான் பூஜை பண்ணிகிட்ருக்கேன். So join me every day. யூடியூப்பில் இருக்குது. யூடியூப்பில் 50 சப்ஸ்கிரைபர்ஸ் வந்ததுக்கப்புறம் தான் வந்து லைவாக ஆரம்பிக்க முடியும். அது கண்டிஷன் இது. ஹரே கிருஷ்ணா ஹரே கிருஷ்ணா ஹரே கிருஷ்ணா. So that's it for today. Thank you for everyone joining me in this. Thank you. Thanks a lot. Bye bye. Good luck. See you tomorrow on 9th July. Bye bye. Good morning. Today is 8th of July, Wednesday. Satyanarayana Puja ஆரம்பிக்க போகிறோம். ஸோ இந்த ரெண்டு ஸ்டிக்கரை போட்டுட்டு will start. Okay, இதான் சாமி ரூம்குள்ளே நான் போகிறேன். ஓகே, இந்த பூவெல்லாம் பாருங்கள் என்னென்ன ரெடி பண்ணியிருக்கேன்னு. உதிரி பூக்கள், மற்ற பூக்கள். ஓகே, அண்ட் சுவாமி எல்லாம் முடிஞ்ச மட்டும் பூவெல்லாம் வச்சு அலங்காரம் பண்ணிட்டேன். ரைட்டா? So this is it. எல்லாத்தையும் ரெடி பண்ணிட்டேன். இங்கே கொஞ்சம் பூக்கள்லாம் இருக்குது. அருகம்புல், வில்வம், வெத்தலை, சம்மங்கி, இந்த பூவு, ரோசஸ், டிஃப்ரெண்ட் ரோசஸ் எல்லாருக்கும் வச்சாச்சு. So I am starting in a minute. இந்த ஸ்டிக்கரை ரெண்டு போட்டுவிட்டு will start. ஸ்டிக்கர்னால் இந்த இது இருக்கு இல்லையா, இந்த தேதி வரும். ஓகே, அப்புறம் ஸ்டிக்கரில் டெக்ஸ்டில் இன்றைக்கி என்ன போடணும்? 8/7/26 ரேவதி நட்சத்திரம் போட்டு ரேவதி. இது கொஞ்சம் சைஸ் சின்னது பண்ணிடலாம். அதை ஒன்று மேலே இழுத்து விட்டுலாம். இழுத்து விட்டுட்டு அப்ளை பண்ணிவிட்டு கீழே அந்த லைக் கமெண்ட் ஷேர் போட்டுடலாம். Like, comment, share, follow and subscribe. இதை போட்டுட்டு கீழே எடுத்து விட்டுட்டு சங்கல்பம் என்ன சங்கல்பம், சங்கல்பம் பிள்ளையார் பூஜை, சங்கல்பம் பிள்ளையார் பூஜை, நவகிரக பூஜை, அப்புறம் பிள்ளையாருக்கு அருகம்புல்லால பூஜை, அருகம்புல்லால பூஜை, உதிரிப்புக்களால பூஜை, சத்யநாராயண சுவாமி பூஜை, மகாலட்சுமி பூஜை, வில்வாஷ்டகம், பஞ்சாயத சோஸ்திரம், அஞ்சனேய சோஸ்திரம், அப்புறம் ஆர்த்தி, ஆர்த்தி, அவ்வளோதான். சரியா? ஹரே கிருஷ்ண ஹரே கிருஷ்ண ஹரே கிருஷ்ண ஹரே கிருஷ்ண ஹரே கிருஷ்ண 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 ஹரே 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 ராம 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 ஹரே ஹரே. நீலகண்ட முத்துஞ்சய சுரேஷாய சதா சிவ சிவன் மகாதேவ நம. குரு பிரம்மா குரு விஷ்ணு குரு தேவ மகேஸ்வரா குரு சாட்சா பரபிரம்ம.